श्रीनारायणभट्टपादविरचितं श्रीमन्नारायणीयं शतदशकात्मकम्। ॐ श्रीकृष्णाय परब्रह्मणे नमः। भगवन्महिमा सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावत् भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचादिया वा पचति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यदच्चादित परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोल्लोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधरललितकला यावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं। लक्ष्मीनिःशङ्कलीला निलयनममृतस्यन्दसन्दोगमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ। कष्टासे सृष्टिचेष्टा बहुतर भवकेदावः जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने। नो चेज्जीवा कथं वा मधुरतरमिदं त्वद्वुपश्चित्रसार्धं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि अर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकफल पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थमर्तिव्रजोऽयम्। कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषाद् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम्। त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्पीतभाग्याः
त्वं चात्मा राम एव अतुलगुणगणाधार शौर्ये नमस्ते। ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसिना क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन्नमस्ते। दशकं 2 भगवत् रूपम्। सूर्यस्पर्ति किरीटमूर्ध्वतिलक प्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगम् कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजाद्युतिपदां मूर्तिं तवार्तिच्छिदम्। यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यतुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो। तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि। तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयाद चापलबलात् चापल्यवार्तोऽधभूत्। लक्ष्मीस्तावकरामणीयकहृतै वेयं परेष्वस्तिरे अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ज्ञानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषां वसति स्थिरैव दयित प्रस्तावदत्तादरा। एवं भूतमनोज्ञतानवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परिच्छिद्रसायनमयं चेतोहरं शृण्वतां सद्य प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्च्छोद्भवैः। एवं भूततया हि भक्त्यभिहितो योगः स योगत्वयात् कर्मज्ञानमयाद् वृषोत्तमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैः लभ्या रमावल्लभा। निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यपलं यदौपनिषदज्ञानोपलभ्यं पुनः। तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी। अत्यायासकराणि कर्मपटलानाचर्यनिर्यन्मलाः
भोदे भक्तिपते तवाच्युचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपते परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतजरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढरसार्द्रता द्रुततरम् वातालयाधीश्वर गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरु भगवन्नमस्ते। दशकं 3 भक्तस्वरूपम् पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तं भवति बत विष्णो कुरु दयाम् भवत्पादाम्भोज स्मरणरसिको नामनि विहान् अहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृताम् मदीयक्लेशौग प्रशमनदशा नाम कियती न के लोकेऽस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते मुनिप्रौढारूढाः जगति खलु गूढात्मगतयः भवत्पादाम्बोज स्मरणविरुजो नारदमुखाः चरन्तीश स्वैरं सतत परिनिर्भातपरचित् सदानन्दाद्वैत प्रसर परिभग्ना किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेद् अशेषक्लेशौगं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचः भवेन्मिथ्यारत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थमपरम् विधूय क्लेशान्मे कुरु चरणयुग्मं द्रुतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथ ते पादतुलसी परिग्राणे ग्राणं श्रवणमपि ते चारुचरिते प्रभूता दिव्यादि प्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिविहो यथा विस्मर्यासं दुरुपशमपीडापरिभवान् मरुद्गेहादीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते माभूद्वरद गदभारं प्रशमयन् भवद्भक्तो तंसं झटिति कुरु माकं सदमन किमुक्तैर्भूयोभिः तव हि करुणा यावदुदीयाद् अहं तावत्तेव प्रहितविविधार्थप्रलपितः
पुरक्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्ति व्यक्तं नतिनुति निषेवा विरचयन् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते। दशकं 4 अष्टाङ्गयोगम्। कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृत् आस्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारयेम दिशणां मुहुर्मुहुः तेन भक्तिरमनन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचरिशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरथः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनः मङ्क्षुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयैः अन्नयत्यज सुषुम्नयाशनैः लिङ्गदेहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षकैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितो तमहरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलयेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविविध्य जगदण्डमोजसा तस्य च क्षितिपयो महोनिलद्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युति न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् अच्छरन्तमनिलेश पाहि मां गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते। दशकं 5 विराटपुरुषोत्पत्तिः। व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतपक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयं नो मृत्युश्च तदामृतं च समभून् नाग्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यताखिल परानन्दप्रकाशात्मना कालकर्मगुणाश्च जीवनविहा
विश्वं च कार्यं विभो चिल्लीलारतिमेयुषी त्वयि तदा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च्वद्विपरार्धकालविगता वीक्षां सृशिक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधः तस्यास्य सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात्रिविधताम् आसाद्य वैकारिको भूयस्तैजसतामसाविति भवन् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनो वग्नीन्द्राच्युतमित्रकान् विदुविधिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाह्व्योमततः ससर्जितविभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोतचरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनाद् आद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणाः देवाश्च जाता पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुण तत्त्वान्यमून्याविशं श्रेष्ठा शक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं व्यदाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्बिन्दन्न कृताश्चतुर्दश जगद्रूपं विराडाह्वयं साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मको निर्बातोऽसि मरुत्पुरातिपसमां त्रायस्व सर्वामयात् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायणम् अखिलगुरो भगवन् नमस्ते।